श्रीलक्ष्मी कवचम् लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयधात्री धनधात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचस्यास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितम् भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्द्या च गर्भिणी भवेत् धारयेत् यदि कण्ठे च अथवा वामबाहुके यः पठेत् नियतो भक्त्या स एव विष्णुवत् भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चन महेतले पठेत्वा पाठयेत्वापि शृणुयात् श्रावयेदपि सर्वपापविमुक्तस्तु लभते परमां गतिम् संकटे विपदे घोरे तथा च गगने वने राजद्वारे च नौकायां तथा चरणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्द्या त्रिपक्षं शृणुयात् यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनम् शृणुयाद्यः शुद्धबुद्ध्या धौमासौ विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगात् विमुच्येत पठनासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापये नियतं गेहे अग्निश्चौरभयं क्वचित् शृणुयाद्धारयेत्वापि पठेत्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्या शक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसे ध्रुवम् इति श्रीलक्ष्मी कवचं नाम स्तोत्रं सम्पूर्णम्।